ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकास्पाण्डवाश्चैव किमकुर्वति सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं रूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुक्ती युयुधानो विराटस्य द्रुपदश्च महारथः युद्धकेतुश्चेकितानः काशीराजश्च वीर्यवान् कुन्तिभोजश्च शैब्यश्च नरपौङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि घोषोत्तम नायका मम सैन्यस्य सन्न्यासं तान् ब्रवीमि। भवान् भीष्मश्च कर्णश्च कृपश्च शमितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्तेजश्च जीविताः मामाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्रिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जज्ञयन् हर्षं गुरुभृत्तः पितामहः सिंहनादं विनोक्तैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रदवानपगोमुखाः सहसैवाभ्यन्तशस्तप्तुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते ततः चन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वसहृदिवीपते सौभद्रश्च महाबाहुः शङ्खान् दत्त्वा कृतकृतः
घोषो धार्तराष्ट्राणां हृदयानि यदारयत् नभश्च पृथिवीं चैव तुमुलो वेणुनालयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रबुद्धे शस्त्रसम्पादे तनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाव्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतान् निरीक्षेऽहं योद्धुं कामानवस्थितान् तैर्मया सह योद्धव्यम् अस्मिन् प्रणतमुद्यमे